Hare Krishna, everyone. On the auspicious occasion of Navaratri, we are learning Bhavani Ashtakam. We have learned the fourth verse in the prose mode. Today we will learn the same in the tune. All of you repeat after me. न जानामि पुण्यं न जानामि तीर्थ न जानामि पुण्यं न जानामि तीर्थम् न जानामि पुण्यं न जानामि तीर्थ न जानामि पुण्यं न जानामि तीर्थम् न जानामि मुक्तिं लयं वा कदाचित् न जानामि मुक्तिं लयं वा कदाचित् न जानामि मुक्तिं लयं वा कदाचित् न जानामि लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि मातर्गतिस्त्व मातः न जानामि भक्तिं व्रतं वापि मातः न जानामि भक्तिं व्रतं वापि मातः न जानामि व्रतं वापि मातः गतिस्त्वं गतिस्त्वं त्वमेका भवानी त्वमेका भवानी गतिस्त्वं गतिस्त्वं त्वमेका भवानी गतिस्त्वं भवानी। Two lines. न जानामि पुण्यं न जानामि तीर्थ न जानामि मुक्तिं लयं वा कदाचित् जानामि पुण्यं जानामि तीर्थं न जानामि लयं कदाचित् न जानामि पुण्यं न जानामि तीर्थ न जानामि मुक्तिं लयं वा कदाचित् न जानामि पुण्यं न जानामि तीर्थं न जानामि लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि मातः गतिस्त्वं गतिस्त्वं त्वमेका भवानी न जानामि व्रतं वापि गतिस्त्वं गतिस्त्वं त्वमेका भवानी न जानामि भक्तिं व्रतं वापि मातः गतिस्त्वं गतिस्त्वं त्वमेका भवानी न जानामि व्रतं वापि मातः त्वमेका भवानी। Verse number 5. कुकर्मी कुकर्मी कुसंगी कुसंगी कुबुद्धि कुबुद्धि कुदासः उदासः कुलाचारहीनः कुलाचारहीनः कदाचारलीनः कदाचारलीनः कुदृष्टिः कुदृष्टिः कुवाक्यप्रबन्धः कुवाक्यप्रबन्धः सदाहं सदाहं गतिस्त्वं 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 त्वमेका भवानी। त्वमेका भवानी। Let us see the translation. I performed bad deeds, associated with bad company, cherished bad thoughts, have been a bad servant. I did not perform my traditional duties, deeply engaged in bad conducts. My eyes saw with bad intentions, tongue always spoke bad words. You are my refuge, you alone are my refuge, O Mother Bhavani. Let us learn in the prose mode each of the lines. Somehow the first line has gone. Kukarmi. Kukarmi. I'm sorry, because the screen has been shaking all the while, so I could not read fully. You set the screen once for all. Let me see the Sanskrit as well as the English version. थोड़ा छोटा हो गया तो भी चलेगा. Kukarmi. Kukarmi. I'm sorry, again the screen has been Prabhuji, you wanted moving. Big now the font was to be changed, so it went out. You keep it where both Hindi and Actually, English are so there. Now, जिसको okay. जैसा भी चाहिए वो बड़ा करने दो, छोटा करने दो. But see that the entire shloka, Sanskrit and English are on the screen. Okay. Otherwise, you go on making changes and again in between there are issues. Kukarmi, kusangi, kubuddhi, kudasaha. Kukarmi, Kusangi, kubuddhi, kudasaha. Kulacharahina, kadacharalinaha. Kulacharahina, kadacharalinaha. Though hinaha is there, while reading fully, that her will be suppressed. Kudrushti kuvakya prabandha sadaham. Kudrushti kuvakya prabandha sadaham. Gatistvam gatistvam tvameka bhavani. Gatistvam tvameka bhavani. Two lines. Kukarmi kusangi kubuddhi kudasaha kulacharahina kadacharalinaha. Kukarmi Kudrushti kuvakya prabandha sadaham gatistvam gatistvam tvameka bhavani. Kudrushti kuvakya prabandha sadaham gatistvam gatistvam tvameka bhavani. Pura shlok. Kukarmi kusangi kubuddhi kudasaha kulacharahina kadacharalinaha kudrushti kuvakya prabandha sadaham gatistvam gatistvam tvameka bhavani. Kukarmi kusangi kubuddhi kudasaha kulacharahina kadacharalinaha kudrushti kuvakya prabandha sadaham gatistvam tvameka bhavani. Prabandham sadaham gatistvam gatistvam tvameka bhavani. Now we will learn in the tune line by line. Kukarmi kusangi kubuddhi kudasaha. Kukarmi kusangi kubuddhi kudasaha. Kukarmi kusangi kubuddhi kudasaha. Kukarmi kusangi kubuddhi kudasaha. Kulacharahina kadacharalinaha. Kulacharahina kadacharalinaha. Kulacharahina kadacharalinaha. Kulacharahina kadacharalinaha. कुदृष्टि कुवाक्य प्रबन्धः सदाहम्। कुदृष्टि कुवाक्य कुदृष्टि कुवाक्य प्रबन्धः सदाहम्। कुदृष्टि गतिस्त्वं गतिस्त्वं त्वमेका भवानी। गतिस्त्वं गतिस्त्वमेका भवानी। गतिस्त्वं गतिस्त्वं त्वमेका भवानी। गतिस्त्वमेका भवानी। Two lines. कुकर्मी कुसंगी कुबुद्धि कुदासः कुलाचारहीनः कदाचारलीनः। कुकर्मी कुसंगी कुसंगी कुलाचारलीनः। कुकर्मी कुसंगी कुबुद्धि कुदासः कुलाचारहीनः कदाचारलीनः। कुकर्मी कुसंगी कुबुद्धि कुलाचारहीनः कदाचारलीनः। कुदृष्टि कुवाक्य प्रबन्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। कुदृष्टि त्वमेका भवानी। कुदृष्टि कुवाक्य प्रबन्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। कुदृष्टि कुवाक्य प्रबन्धः सदाह गतिस्त्वं त्वमेका भवानी। पूरा श्लोक। कुकर्मी कुसंगी कुबुद्धि कुदासः कुलाचारहीनः कदाचारलीनः। कुदृष्टि कुवाक्य प्रबन्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। कुकर्मी कुसंगी कुबुद्धि कुदासः त्वमेका भवानी। कुकर्मी कुसंगी कुबुद्धि कुदासः कुलाचारहीनः कदाचारलीनः। कुदृष्टि कुवाक्य प्रबन्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। कुकर्मी कुबुद्धि कुदासः कदाचारलीनः। त्वमेका भवानी। Verse number 6. Once for all, इसका font छोटा कर दो so that we can see. Otherwise, we will be moving in between. I'm trying to make it small. हाँ, yes, चलेगा। जिनको चाहिए वो बड़ा करें। हाँ, ठीक है। प्रजेशम प्रजेशं रमेशम रमेशं महेशम महेशं सुरेशम सुरेशं दिनेशम दिनेशं निशीशेश्वरम निशीशेश्वरं निशीथेश्वरम निशीथेश्वरं वा कदाचित् न जानामि तान्यत् सदाहं सदाहं शरण्ये शरण्ये गतिस्त्वं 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 त्वमेका भवानी। त्वमेका भवानी। Meaning दिखाओ। Little do I know about the Lord of creation, Brahma, the Lord of Rama, Goddess Lakshmi, that is Vishnu, the great Lord Shiva, the Lord of the Devas, Indra, the Lord of the day, Surya, or the Lord of the night, Chandra. I do not know about other gods, but always seeking your refuge. You are my refuge. You alone are my refuge, O Mother Bhavani. Prajesham, Ramesham, Mahesham, Suresham. Prajesham Ramesham Ramesham Mahesham Suresham. Dinesham, Nishitheshwaram va kadachit. Dinesham Nishitheshwaram va kadachit. Na janami chanyat sadaham sharanye. न जानामि सदाहं शरण्ये। गतिस्त्वं गतिस्त्वं त्वमेका भवानी। गतिस्त्वं गतिस्त्वं त्वमेका भवानी। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित्। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित्। न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। न जानामि सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। पूरा श्लोक। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित्। न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित्। जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। Let us learn line by line in the tune. Prajesham Ramesham Mahesham Suresham. Prajesham Ramesham Mahesham. Prajesham Ramesham Mahesham Suresham. Prajesham Ramesham Mahesham Suresham. Dinesham Nishitheshwaram va kadachit. Dinesham Nishitheshwaram va kadachit. Dinesham Nishitheshwaram va kadachit. Dinesham Nishitheshwaram va kadachit. न जानामि चान्यत् सदाहं शरण्ये। न जानामि चान्यत् शरण्ये। जानामि चान्यत् सदाहं शरण्ये। न जानामि चान्यत् सदाहं शरण्ये। गतिस्त्वं गतिस्त्वं त्वमेका भवानी। गतिस्त्वं गतिस्त्वं त्वमेका भवानी। गतिस्त्वं गतिस्त्वं त्वमेका भवानी। गतिस्त्वं गतिस्त्वं त्वमेका भवानी। Two lines. Prajesham Ramesham Mahesham Suresham दिनेशं निशीथेश्वरं वा कदाचित्। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निषिद्धेश्वरं वा कदाचित्। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीतेश्वरं वा कदाचित्। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निषिद्धेश्वरं वा कदाचित्। न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। न जानामि जानामि चान्यत् शरण्ये गतिस्त्वं त्वमेका भवानी। न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। पुरश्लो प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीतेश्वरं वा कदाचित्। न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निषिद्धेश्वरं वा कदाचित्। जानामि चान्यत् शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीतेश्वरं वा कदाचित्। न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निषिद्धेश्वरं वा कदाचित्। न जानामि चान्यत् शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। Verse number 7. विवादे विवादे विषादे विषादे प्रमादे प्रमादे प्रवासे प्रवासे जले जले चानले चानले पर्वते पर्वते शत्रुमध्ये शत्रुमध्ये अरण्ये अरण्ये शरण्ये शरण्ये सदा मां सदा मां प्रपाहि प्रपाहि गतिस्त्वं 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 त्वमेका भवानी। त्वमेका भवानी। Translation: during dispute and quarrel, during despair and dejection, during intoxication and insanity, in foreign land, in water and fire, in mountains and hills amidst enemies, in forest, please protect me. You are my refuge. You alone are my refuge. O Mother Bhavani. Let us learn line by line in the prose mode. Vivade vishade pramade pravase. विवादे विषादे प्रमादे प्रवासे कले चानले पर्वते शत्रुमध्ये जले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि। गतिस्त्वं गतिस्त्वं त्वमेका भवानी। गतिस्त्वमेका भवानी। विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये। विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये। अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानी। अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं त्वमेका भवानी। पूरा श्लोक। विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये। अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानी। विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये। अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानी। Let us learn in the tune line by line. विवादे विषादे प्रमादे प्रवासे। विवादे विषादे प्रमादे प्रवासे। विवादे विषादे प्रमादे प्रवासे। विवादे विषादे प्रमादे प्रवासे। जले चानले पर्वते शत्रुमध्ये। जले चानले पर्वते शत्रुमध्ये। जले चानले पर्वते शत्रुमध्ये। जले चानले पर्वते शत्रुमध्ये। अरण्ये शरण्ये सदा मां प्रपाहि। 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 गतिस्त्वं गतिस्त्वं त्वमेका भवानी। गतिस्त्वं गतिस्त्वं त्वमेका भवानी। गतिस्त्वं गतिस्त्वं त्वमेका भवानी। गतिस्त्वं त्वमेका भवानी। Two lines together. विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये। विवादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये। विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये। विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये। अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानी। अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं त्वमेका भवानी। अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानी। अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानी। पूरा श्लोक। विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये। अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानी। विवादे विषादे प्रमादे प्रवासे जले स्नाने पर्वते समुद्रे अरण्ये सदा मां पाहि गतिस्त्वमेका भवानी। विवादे विषादे प्रमादे प्रवासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं गतिस्त्वं त्वमेका भवानी। विवादे विषादे प्रमादे जले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं त्वमेका भवानी। आज सीखा हुआ श्लोक एक बार मेरे से पारायण होगा फ्रॉम 4 to 7। न जानामि पुण्यं न जानामि तीर्थ न जानामि मुक्तिं लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि मातः गतिस्त्वं गतिस्त्वं त्वमेका भवानी। कुकर्मी कुसंगी कुबुद्धि कुदासः कुलाचारहीनः कदाचारलीनः कुदृष्टिः कुवाक्यप्रबन्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीतेश्वरं वा कदाचित् न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। विवादे विषादे प्रमादे प्रवा Prabhuji, we can't hear you. Hare Krishna, Prabhuji. Yeah, okay. Hare Krishna. Hare Krishna Prabhuji. Mataji, Prabhuji left हुए हैं, शायद ज्वाइन होंगे network issue. That is all. दूसरा है क्या इसमें, है क्या नया? हेलो, हरे कृष्णा। Hare Krishna Mataji. Let us wait Mataji. Hare Krishna Angel Mataji, Chitra Mataji, Hare Krishna. Yes Mataji. उनको कुछ अर्जेंट कॉल आया होगा इसलिए बंद किया होगा। नेटवर्क इशू होगा नहीं तो। I will stop the live stream Mataji.